गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पद आनाशृण्वन्नोति भीषिदसादनम् ॐ महागणाधिपतये नमः। ॐ अस्य रुद्रस्य प्रश्नस्य अनुष्ठुप्छन्दस्य अघोररुषिः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुष एष रुद्रो देवता अग्निकृतचरमायामिष्टिकायागुम्म शतरुद्रे जपे विनियोगः। सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रपङ्क्तयः सप्तानुष्ठुप दे जगत्यौ परमेष्ठीरुषिः श्रीरुद्रो देवता श्रीभवानी शङ्करदेवता प्रीत्यर्थे जपे विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः। दर्शपूर्णमास्यात्मने तर्जनेभ्यां नमः। उञ्चातुर्मास्यात्मने मध्यमाभ्यां नमः। निरूढपशुबन्धात्मने अनामिकाभ्यां नमः। ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः। ॐ सर्वकृत्वात्मने करतरपृष्ठाभ्यां नमः। अग्निहोत्रात्मने अङ्गुहृदयाय नमः। दर्शपूर्णमास्यात्मने शिरसे स्वाहा। चातुर्मास्यात्मने शिखायै वषट। निरूढपशुबन्धात्मने कवचाय हुम्म। ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट। सर्वकृत्वात्मने अस्त्राय पट। अत ध्यानम् ॐ आपातालनभस्थलात् भुवन ब्रह्माणमा विस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत् पूर्णे ध्रुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानवाकां जपन् ध्याये सिद्धये धृतपदं विप्रो विषिञ्चैर्शिवं शुद्धस्फटिकशङ्काशं शुद्धविद्याप्रदायकं शुद्धं सच्चित्सुकानन्दं शुद्धपूर्णं अहं भजे। ॐ नमो भगवते रुद्राय मृत्योर्मे पायि हरि ओम। ॐ शञ्च मे मयश्च मे प्रियञ्च मे नो कामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे मयशश्च मे वशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संवी च मे ज्ञातञ्च मे सूश्च मे प्रसूश्च मे क्षीरञ्च मे लयश्च मे कृतञ्च मे वृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे अभयञ्च मे सूषा च मे सुधिनञ्च मे ॐ नमस्ते रुद्रमन्यवभूतो दैढवे नमः। नमस्ते अस्तु धन्मने भावुभ्यां मुतते नमः। या तैषुः शिवतमा शिवं भभूवते धनुः शिवासरौ या यातवतया नो रुद्रमृडया या ते रुद्रशिवातनोरघोरापापकाशिनि तया नस्तनुवाचन्तमया गिरिशन्ता विचाकशीः या मिठुं गिरिशन्तहस्ते बिभर्णस्तवे शिवान् गिरित्रताङ्कुरुमायि गुंषि पुरुढं जगत शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमि जगद यक्ष्मगुं सुमना असत अध्यवोच दधि वक्ता प्रथमो दव्याभिषक अहिङ्गश्च सर्वाञ्जम्बयन् सर्वाशयातु धान्यः असंव्यस्ताम्रो अरुणवत बभ्रस्य मङ्गलः ये चे मा गुं रुद्रा अभितो दिक्षो श्रिता सहस्रशो वै खा गुं हे धीमहे असव्यो वसर्पति नीलग्रीवा विलोहितः उतैनं गोपा अदृशन्न दृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृढो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीलुषे अतो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः। प्रमुञ्च धन्मनस्त्वगुम्भयोरात्मीयोर्जाम् याश्च चे हस्तैहवः पराता भगवोप अवतत्य धनस्त्वगुं सहस्राख्यशते सुधे निशीर्य शल्यानामुखा शिवो नः सुमना भव
विज्यन्दन कपर्दिनो विशल्यो बाणवागुङ्कुता अनेश न शेषव आभुरश निषङ्गति या ते हेतिर्मे मिलुष्ठ महस्ते बभूवते धनो तयास्मान् विश्वतस्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाया नातताय धृष्णवे उभाभ्यामुत ते नमो भावुभ्यां तव धन्मने परिते धन्मनो येतेरस्मारुणक्तु विश्वतः अतो य इषुदिस्तवारे अस्मनिधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्य पशूनां पतये नमो नमः सस्पिञ्जराय त्रिषीमते पथीनां पतये नमो नमो बभ्रोषाय विव्यादिने नाम्नां पतये नमो नमो हरिकेशाय योपवीतिने पुष्ठानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय स्तपतये रुक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवक्षुताय वौषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्धयते पत्तीनां पतये नमो नमः कृष्णभीता यदावते सत्त्वनां पतये नमः ॐ नमः सहमानाय निव्यादिन आव्यादिनीनां पतये नमो नमो नककुभाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचिरवे परिचराय रण्यानां पतये नमो नमः श्रुकाविभ्यो जिगागुंसद्भ्यो मुष्णतां पतये नमो नमो अशिमद्भ्यो नक्तञ्चरद्भ्य प्रकृन्तानां पतये नमो नम उष्णेचिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वानिभ्यश्च वो नमो नम आतन्वाने प्रधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृज्यभ्यश्च वो नमो नमो स्वपद्भ्यो विद्भ्यभ्यश्च वो नमो नम आसीनेभ्य शयानेभ्यश्च वो नमो नम स्वपद्भ्यो जागद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्य सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः ॐ नमो नम आव्यादिनीभ्यो विविध्यन्तिभ्यश्च वो नमो नम उगणाभ्यस्रगुंहतिभ्यश्च वो नमो नमो घृत्सेभ्यो घृत्सपतिभ्यश्च वो नमो नमो रातेभ्यो रातपतिभ्यश्च वो नमो नमस्ये गणगणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यः रथपतिभ्यश्च वो नमो नम सेनाभ्य सेनानिभ्यश्च वो नमो नम क्षत्रुभ्य सङ्ग्रहीतृभ्यश्च वो नमो नम तक्षद्भ्यो रथकारेभ्यश्च वो नमो नम कुलालेभ्य कर्मारेभ्यश्च वो नमो नम पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नम इषुमध्यो धर्मकृद्भ्यश्च वो नमो नमो मृगभ्यश्वनिभ्यश्च वो नमो नम स्वभ्य स्वपतिभ्यश्च वो नमः
ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपद्दिने च पुलस्तये च नमः सहस्राक्षाय च शतधन्मने च नमो गिरिशाय च शिपिविष्टाय च नमो मीलुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो रुद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नम शीघ्रियाय च शिभ्याय च नम उर्वर्याय च स्थल्प्याय च नम सोतस्याय च दीप्याय च ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुज्ञियाय च नमः सोतस्याय च परिह्याय च नमो याम्याय च खेम्याय च नमो उर्वर्याय च स्थल्प्याय च नमः श्लोक्याय च वसान्याय च वन्याय च कक्ष्याय च नमः श्रवाय च प्रेषवाय च नमः आशुषेणाय च सुरताय च नमः सूराय च वभिन्दते च नमो वर्मिणे च वरुतिने च नमो बिल्विने च कल्विने च नमः श्रुताय च श्रुतसेनाय च ॐ नमो धुन्दुभ्याय च नमो दृष्णवे च पम्भृषाय च नमो दूताय परिचर्याय च नमो निशङ्किनचेषुधिमचे च नमस्तीघ्ने च वैदायुधिने च नमः स्वायुधाय च सुधन्मने च नमः श्रुत्याय च पत्याय च नमः कात्याय च नीप्याय च नमः शूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वर्ष्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईग्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वासुपाय च ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गवे च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रेवदाय च दूरेवदाय च नमो हन्त्रे च हनीयसे च नमो रुखेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कुल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोतरणाय च नमः आतार्याय च लाध्याय च नमः षष्ट्याय च फेम्याय च नमः सिकत्याय च प्रहायाय च ॐ नमः हिरण्याय च प्रपथ्याय च नमः किगोंशिलाय च क्षयनाय च नमः गेह्याय च गेह्याय च नमो गोष्ठ्याय च गेह्याय च नमः स्थल्प्याय च गेह्याय च नमः कात्याय च गवर्हेष्ठाय च नमो आरधर्याय च फेम्याय च नमः पागुंसव्याय च रजस्याय च नमः सुकृत्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः उर्वर्याय च सूम्याय च नमः पर्ण्याय च पर्णसध्याय च नमो पगुरमाणाय च विघ्नते च नमः आकिदते च पक्किदते च नमो वकीरिकेभ्यो देवानागुरुदयेभ्यो नमो विक्षिणकेभ्यो नमो विचिन्मत्केभ्यो नमः आनिरतेभ्यो नमः आमीवत्केभ्यः ॐ द्रापे अन्धसस्पते दरिद्रनीललोयितः एषां पुरुढानामेषां पशूनामाभिर्मारो मोरेषां किञ्चन ममत या ते रुद्र शिवा तनो शिवा विश्वः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तव से कपदिने क्षेधीराय प्रबरामहे मतिं यथा न समषद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरं मृडानो रुद्रो तनो मयस्कृधि क्षेधीराय नमसा विधेमते
यच्छञ्च योश्च मनुरायजे पिदा ततस्याम तव रुद्र प्रणीतौ मानो महान्तमुतमानो अर्भकम् उतमानमुक्षितम् मानो वधीः पितरम् मोत मातम् प्रियामानस्तनुः रुद्ररीरिडः मानस्तोकेतन ये मान आयुषि मानो गोषु मानो अश्वेषुरीरिडः वीरा मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आराते गोग्न उत पूरुषग्नेक्षेद्वीराय सुन्नमस्मैस्ते अस्तु रक्षा च नो अधितधेय भ्रियदा च न शर्मय च धिबर्हाः स्तुहि सुतं गर्त सदैवानं मृगन्न भीममुपहत्नमुग्रम् दृढा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्वपन्तु सेनाः परिणो रुद्रस्य हेतेरुणक्तु परितिष्ठस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्त सनुष्वमीध्वस्तोकायतनयाय मृडया मे लुष्ठमशिव तमः शिवो न सुमना भव परमे रुक्षायुधनिदाय कृत्तिं वसान आचरपि नाकम् बिभ्रदागहि विकीर्द विलोहित नमस्ते अस्तु भगवः याते सहस्रगुंहेतयोऽन्यस्मन्निवपन्तुताः सहस्राणि सहस्रदा बाह्योस्तव हेतयः तासामीशानो पराचीनामुकाकृधि ॐ सहस्राणि सहस्रसो ये रुद्रा अतिभूम्याम् एषागो सहस्रयोचने वतन्मानि तन्मसि अस्मिन् महात्यर्णवे अन्तरिक्षे भवा अधि नीलग्रीवाहसिति कण्ठा सर्वा अधाक्षमाचराः नीलग्रीवासिति कण्ठा दिवगो रुद्रा उपसृताः ये रुक्षेषु शस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिपासकः पर्दिनः ये अन्येषु विद्यन्ते पात्रेषोऽपि भतो जनान्न ये पतापतिरक्षय ऐलभृदा यव्युधः ये स्थितानि प्रचरन्ते शुकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुन्तश्च दिशो रुद्रा उपस्थिरे तेषागुंसहस्रयोचने वतन्मानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवेढामन्नो वातो वर्ढमिटवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रचीचि दशोदीचि दशोध्वासेभ्यो नमस्त्रेण मृडयन्ते यं जिष्मो यश्च नो ज्येष्ठितं वो जम्भे ददामि ॐ नमस्ते नमो हिरण्यबाहवे नमः सहमानाय नमः आव्यादिनीभ्यो नमो भवाय च नमो ज्येष्ठाय च नमो दुन्दुभ्याय च नमः सोमाय च नमः हिरण्याय च द्रापे सहस्राणि एकादश सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भव स्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म शिवो मे अस्तु सदा शिवो
ಓಂ ನಮೋ ಹಿರಣ್ಯ ಭಾವೇ ಹಿರಣ್ಯ ವರ್ಣಾಯ ಹಿರಣ್ಯ ರೂಪಾಯ ಹಿರಣ್ಯ ಪತಯ ಮಿಕಾಪತಯ ಪಶುಪತಯೇ ನಮೋ ನಮಃ. ಋತಗುಂ ಸತ್ಯಂ ಪರಂ ಬ್ರಹ್ಮ ಕೃಷ್ಣ ಪುರುಷಂ ಕೃಷ್ಣ ಪಿಂಗಲಂ ಊರ್ಧ್ವರೇ ತ್ವಂ ವಿರೂಪಾಕ್ಷಂ ವಿಶ್ವರೂಪಾಯ ವೈ ನಮೋ ನಮಃ. ವಿಶ್ವಂ ಭೂತಂ ಭುವನಂ ಚಿತ್ರಂ ಬಹುಧಾ ಜಾತಂ ಜಾಯಮಾನಂ ಚಯತ ಸರ್ವೋ ಹೇಷ ರುದ್ರ ತಸ್ಮೈ ರುದ್ರಾಯ ನಮೋ ಅಸ್ತು. ಕದ್ರುದ್ರಾಯ ಪ್ರಚೇತಸೆ ಮೀಲುಷ್ಠಮಾಯ ತವ್ಯಾಸೆ ವೋಚೇಮಶಂತಮಗುಂ ಹೃದೇ ಸರ್ವೋ ಹೇಷ ರುದ್ರ ತಸ್ಮೈ ರುದ್ರಾಯ ನಮೋ ಅಸ್ತು. ಅಪೈ ಮೃತ್ಯು ಅಮೃತನ್ ನಾಗನ್ ವೈವಸತೋ ನೋ ಅಭಯಂ ಕೃಣೋತೋ ಪರ್ಣಂ ವನಸ್ಪತೆರಿವಾಭಿನ ಶ್ರೀಯತಾ ಗುಂರೈ ಸಚತಾನ ಸಚಿಪತಿ ಪರಂ ಮೃತ್ಯೋ ಅನು ಪರೇ ಹಿ ಪಂತಾಮ್ಯಸ್ತೆ ಸೈತುರೋ ದೇವಯಾನಾತ ಚಕ್ಷುಷ್ಮದೆ ಚುಣ್ಮತೆ ದೇ ಬ್ರವೀಮಿ ಮಾನ ಪ್ರಜಾ ವ್ರೀರೀಷೋ ಮೋತ ವೀರಾನ್ ವಾತಂ ಪ್ರಾಣಾನ್ ಮಸಾವಾರ ಭಾಮಹೇ ಪ್ರಜಾಪತಿಯೋರ್ಭುವನಸ್ಯ ಗೋಪಾಃ ಸನಾ ಮೃತ್ಯೋತ್ರಾಯುಷ ಪಾತ್ಮಗುಂಹಸೋ ಜೋ ಜೀವಾ ಜರಾಮಸೀಮಹಿ ಅಮೃತತ್ರ ಭೂಯಾ ದದಯದ್ಯಮಸ್ಯ ಬೃಹಸ್ಪತೆರಮುಂಚ ಪ್ರತ್ಯೋಹತಾಮಸ್ವಿನಾ ಮೃತ್ಯುಮಸ್ಮಾ ದೇವಾನಾ ಮಗ್ನೇ ಬಿಷಜಾ ಸಚಿಭಿ ಹರಿಗುಂಹರಂತ ಮುನಿಯಂತ ದೇವಾ ವಿಶ್ವಶೇಷಾನ ಮೃಢಭಂಮತೀನಾಂ ಬ್ರಹ್ಮ ಸ್ವರೂಪ ಮನುಮೇ ದಯಾಗ ದಯನಮ್ಮ ವಿಕ್ರಮಶ್ವ ಶಲ್ಕೇರಗ್ನಿಮಿಂದಾನ ಉಭವೋ ಲೋಕೋಸನೇಮಹಂ ಉಭಯೋ ಅಲೋಕಯೋ ಅರುದ್ವಾತಿ ಮೃತ್ಯಂತರಾಮ್ಯಂ ಮಾಚ್ಛಿಧೋ ಮೃತ್ಯೋ ಮಾಮೇ ಬಲಂ ಮಾವಿಬ್ರುಹೋ ಮಾ ಪ್ರಮೋಷಿ ಪ್ರಜಾ ಮಾಮೇರೀಢ ಆಯುರುಗ್ರ ನು ಚಕ್ಷ ಸಂತ ವಿಷಾ ವಿಧೇಮ ಮಾನೋ ಮಹಾಂತ ಮುತಮಾನ ಉಕ್ಷಿತಂ ಮಾನ ಉಕ್ಷಂತು ಮುತಮಾನ ಉಕ್ಷಿತಂ ಮಾನೋ ವಧೀಪ್ಯತ ನಮೋತ ಮಾತಂ ಪ್ರಿಯಾಮಾನ ಸ್ತನುವೋ ರುದ್ರರೀರಿಡ ಮಾನಸ್ತೋಕೇತನ ಯೇ ಮಾನ ಆಯುಷಿ ಮಾನೋ ಘೋಷು ಮಾನೋ ಅಶ್ವೇಷು ರೀರಿಡ ವೀರಾನ್ ಮಾನೋ ರುದ್ರ ಭಾಮಿತೋ ವಧೀರ್ ಹವಿಷ್ಮಂತೋ ನಮಸಾ ವಿಧೇಮತೆ ಪ್ರಜಾಪತೆ ನತ್ವದೇತಾನ್ಯನ್ಯೋ ವಿಶ್ವಾಜಾತಾನಿ ಪರಿತಾನ್ನ ಭೂವ ಯತ್ಕಾಮಸ್ತೆ ಜುಹೋಮಸ್ತನೋ ಅಸ್ತು ವಯಂಗಸ್ಯಾಮ ಪದಯೋರಯೀನಾಂ ಸ್ವಸ್ತಿಧಾ ವಿಶಸ್ಪತಿ ರುತ್ರಃ ಇಮೃತೋ ವಶಿ ರುಢೇಂದ್ರ ಪುರಯೇ ತುನಃ ಸ್ವಸ್ತಿಧಾ ಅಭಯಂಕರಃ ತ್ರಯಂಬಕಂ ಯಜಾಮಹೆ ಸುಗಂಧಿಂ ಪುಷ್ಟಿವರ್ಧನಂ ಉರ್ವಾರುಕಮಿವ ಬಂಧನಾ ಮೃತ್ಯೋರ್ಮುಖ್ಯ ಮಾಮೃತ ಆತ ಏತೇ ಸಹಸ್ರಮಯುತಂ ಪಾಶಾ ಮೃತ್ಯೋಮರ್ತ್ಯಾಯ ಹಂತವೇ ತಾನ್ಯಜ್ಞಸ್ಯ ಮಾಯಾ ಸರ್ವಾನಮಯ ಜಾಮಹೇ ಮೃತ್ಯುವೇ ಸ್ವಾಹ ಮೃತ್ಯುವೇ ಸ್ವಾಹ. ಓಂ ನಮೋ ಭಗವತೆ ರುದ್ರಾಯ ವಿಷ್ಣಾವೇ ಮೃತ್ಯೋರ್ಮೇ ಪಾಹಿ ಹರಿ ಓಂ. ಅಗ್ನಾ ವಿಷ್ಣು ಸಜೋಷೇಮ ವಧಂತು ವಾಂಗಿರಃ ದ್ಯುಮ್ನೈರ್ವಾಜೇಭಿರಾಗತಂ ವಾಜಶ್ಚ ಮೇ ಪ್ರಸವಶ್ಚ ಮೇ ಪ್ರಯತಿಶ್ಚ ಮೇ ಪ್ರಸಿತಿಶ್ಚ ಮೇ ಧೀತಿಶ್ಚ ಮೇ ಕೃತಶ್ಚ ಮೇ ಸ್ವರಶ್ಚ ಮೇ ಶ್ಲೋಕಶ್ಚ ಮೇ ಶ್ರಾವಶ್ಚ ಮೇ ಶ್ರುತಿಶ್ಚ ಮೇ ಜ್ಯೋತಿಶ್ಚ ಮೇ ಸುಹಶ್ಚ ಮೇ ಪ್ರಾಣಶ್ಚ ಮೇ ಪಾನಃ ಚ ಮೇ ವ್ಯಾನಶ್ಚ ಮೇ ಶುಶ್ಚ ಮೇ ಚಿತ್ತಂಚ ಮಾಧಿಪತ್ಯಂಚ ಮೇ ವಾಚ ಮೇ ಮನಶ್ಚ ಮೇ ಚಕ್ಷುಶ್ಚ ಮೇ ಶ್ರೋತ್ರಂಚ ಮೇ ದಕ್ಷಶ್ಚ ಮೇ ಬಲಂಚ ಮೋಧಿಧಂಚ ಮೇ ಸಹಶ್ಚ ಮ ಆಯುಶ್ಚ ಮೇ ಜರಾ ಚ ಮೇ ಆತ್ಮಾ ಚ ಮೇ ತನುಶ್ಚ ಮೇ ಶರ್ಮ ಚ ಮೇ ವರ್ಮ ಚ ಮೇ ಗಾನಿ ಚ ಮೇ ಸ್ಥಾನಿ ಚ ಮೇ ಪರಗೂಷಿ ಚ ಮೇ ಶರೀರಾಣಿ ಚ ಮೇ. ಓಂ ಜ್ಯೇಷ್ಠಂಚ ಮಾಧಿಪತ್ಯಂಚ ಮೇ ಮನ್ಯುಶ್ಚ ಮೇ ಭಾಮಶ್ಚ ಮೇ ಮಶ್ಚ ಮೇ ಮಶ್ಚ ಮೇ ಭಶ್ಚ ಮೇ ಜೇಮಾ ಚ ಮೇ ಮಹಿಮಾ ಚ ಮೇ ವರಿಮಾ ಚ ಮೇ ಪ್ರತಿಮಾ ಚ ಮೇ ವರ್ಷ್ಮಾ ಚ ಮೇ ದ್ರಾಧೂಯಾ ಚ ಮೇ ವೃದ್ಧಂಚ ಮೇ ವೃದ್ಧಿಶ್ಚ ಮೇ ಸತ್ಯಂಚ ಮೇ ಶ್ರದ್ಧಾ ಚ ಮೇ ಜಗಚ್ಚ ಮೇ ಧನಂಚ ಮೇ ವಶಶ್ಚ ಮೇ ಯಶಶ್ಚ ಮೇ ತೃಷಿಶ್ಚ ಮೇ ಕ್ರೀಡಾ ಚ ಮೇ ಮೋಧಶ್ಚ ಮೇ ಜಾತಂಚ ಮೇ ಜನಿಷಮಾನಂಚ ಮೇ ಸೂಕ್ತಂಚ ಮೇ ಸುಕೃತಂಚ ಮೇ ವಿತ್ತಂಚ ಮೇ ವೇದ್ಯಂಚ ಮೇ ಸುಖಾಭೂತಂಚ ಮೇ ಭವಿಷ್ಯಚ ಮೇ ಸುಗಂಚ ಮೇ ಸುಪತಂಚ ಮೇ ವರ್ಷ್ಮಾ ಚ ಮೇ ದ್ರಾಧೂಯಾ ಚ ಮೇ ಕ್ಲುಪ್ತಂಚ ಮೇ ಕ್ಲುಪ್ತಿಶ್ಚ ಮೇ ಮತಿಶ್ಚ ಮೇ ಸುಮತಿಶ್ಚ ಮೇ. ಓ
ओम शंच मे प्रियंच मे अनुका च मे कामश्च मे सौमनश्च मे भद्रंच मे श्रेयश्च मे वशश्च मे यशश्च मे भगश्च मे द्रविणंच मे यंता च मे धर्ता च मे मतिश्च मे ध्रुमतिश्च मे विश्वंच मे महश्च मे समीच मे ज्ञातंच मे सूश्च मे प्रसीश्च मे क्षीरंच मे लयश्च मे कृप्तंच मे कृप्तिश्च मे गतिश्च मे जीवातुश्च मे दीर्घायुत्वंच मे नमित्रंच मे अभयंच मे सुगाच मे सूढाच मे सुधिनंच मे ओम ऊर्च मे सुंद्रुता च मे पयश्च मे रसश्च मे धृतंच मे मधु च मे सग्दिश्च मे सपितिश्च मे ऋचिश्च मे वृषश्च मे रायश्च मे ज्येतंच मे रयिश्च मे रायश्च मे पुष्टंच मे पुष्टिश्च मे युभुच मे प्रभुच मे भवुच मे भूयश्च मे पूर्णंच मे पूर्णतरंच मे क्षितिश्च मे कूयवाश्च मे नंच मे शुश्च मे विरुधश्च मे मतिश्च मे सिमतश्च मे तिलाश्च मे मुद्घाश्च मे खल्वाश्च मे गोधूमाश्च मे वसुराश्च मे प्रियंगश्च मे नंच मे निवाराश्च मे ओम अश्माच मे मृत्तिकाच मे गृहश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यंच मे नञ्च मे शुश्च मे क्षीरंच मे लयश्च मे लोहंच मे प्रियंच मे अनुकाश्च मे लोहश्च मे कृष्टपत्यंच मे कृष्टपत्यंच मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तंच मे वित्तिश्च मे वेद्यंच मे भूतंच मे भूतिश्च मे वसुत मे वसुतिश्च मे कर्म च मे वर्म च मे गानि च मे स्थानि च मे परगुंसि च मे शरीराणि च मे ओम अग्निश्च मे इंद्रश्च मे सोमश्च मे इंद्रश्च मे सविताश्च मे इंद्रश्च मे सरस्वतीश्च मे इंद्रश्च मे धृतिश्च मे इंद्रश्च मे बृहस्पतिश्च मे इंद्रश्च मे मित्रश्च मे इंद्रश्च मे त्वं वरुणश्च मे मरुतश्च मे त्वष्टा च महिंद्रश्च मे धाता च मे विष्णुश्च मे इंद्रश्च मे द्यौश्च मे इंद्रश्च मे दिशश्च मे इंद्रश्च मे मरुतश्च मे इंद्रश्च मे अश्विनौ च मे देवा इंद्रश्च मे दृष्टिश्च मे वस्मा च मे द्वाद्वया सोमश्च मे द्यौश्च मे इंद्रश्च मे दिशश्च मे इंद्रश्च मे मूर्ध्वा च मे इंद्रश्च मे प्रजापतिश्च मे इंद्रश्च मे ओम अगुंसुश्च मे दाभ्यश्च मे धिपतिश्च मे उपागुंसुश्च मे सोमश्च मे मैत्रावरुणश्च मे आर्योजनश्च मे पातिवतश्च मे सुतश्च मे मैत्रावरुणश्च मे वैश्वदेवश्च मे धृतिश्च मे वैश्वानरश्च मे ऋतुग्रहश्च मेति ग्राह्याश्च मे इन्द्रवायश्च मे सोमश्च मे धृतिश्च मे मैत्रावरुणश्च मे सारस्वतश्च मे पौष्णश्च मे आर्योजनश्च मे ओम विद्मश्च मे भर्यश्च मे वेधिश्च मे धिष्णीयाश्च मे द्रोणकलशश्च मे स्वगाकारश्च मे पात्निवतश्च मे हार्योजनैश्च मे द्रोणकलशश्च मे प्रूतभृच्च मे आधवनीयश्च मे मैत्रावरुणश्च मे हार्योजनश्च मे सुघश्च मे स्वगाकारश्च मे पुरोडाशाश्च मे पचताश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे अन्धितिश्च मे कृतिश्च मे अवोरात्रियो अरुष्ट्या बृहद्दुरन्तरे च मे यज्ञेन कल्पताम् स्वगाकारश्च मे स्रोतश्च मे वायुश्च मे धृतादृश्च मे अवोरात्रियो अरुष्ट्या बृहद्दुरन्तरे च मे यज्ञेन कल्पताम् ओम गर्भाश्च मे वत्साच मे त्रिवी च मे त्रयी च मे दित्यवाच मे दित्योही च मे पञ्चावी च मे पञ्चावी च मे त्रिवत्सस्य मे त्रिवत्साच मे तुर्यवाच मे तुर्योही च मे पष्टवाच मे पुष्टोही च मे मुख्या च मे रुढभश्च मे मेहश्च मे नर्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां ज्ञो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां प्राणा यज्ञो न कल्पतां
ओम एका च मे तिस्रस्य मे पञ्च च मे सप्त च मे नव दश च मे एकविंशति च मे त्रयोविंशति च मे पञ्चविंशति च मे सप्तविंशति च मे नवविंशति च मे अष्टविंशति च मे एकविंशति च मे पञ्चविंशति च मे सप्तविंशति च मे अष्टविंशति च मे त्वष्टा च मे चतुश्च मे अष्टौ च मे द्वादश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टिगुंश्च मे द्वात्रिगुंश्च मे चष्टिगुंश्च मे चत्वारिगुंश्च मे अष्टाविगुंशति द्वात्रिगुंश्च वाजश्च प्रचवश्च अपिजश्च कृतश्च सुवश्च मूर्धाञ्च आन्त्यायनश्च भुवनश्च भुवनश्च द्विपदिश्च ॐ इडा देवः मनुरज्ञानी बृहस्पतिरुक्ता मदानी सगुंशिषदिक्ते देवा सूक्तवाच पृथिवे मातर्मा मायिगुंषे मधुवनिषे मधुजनिषे मधुवक्ष्यामि मधुदिश्यामि मधुमतीन् देवेभ्यो वाचमुद्या सगुंशुश्रूषेण्या अम्म मनुष्येभ्यस्तम् शोभायेऽपि नुमदन्तो ॐ नमः सहनावतु सहनौ भुनक्तु सह वीर्य करवावहै तेजस्विनामावधूतमस्तु मा विद्वेषावहै ॐ शान्ति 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 ॐ। सहस्रशीडे तस्य नारायणपुरुषो नुष्टुप जपे विनियोगः ॐ सहस्रशीर्ढा पुरुष सहस्राक्षस्रपान् स भूम्यो विश्वतो अरुक्त्वा त्यतिष्ठ दशाङ्गुलम् पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उताम्रो तत्त्वशेषा नो यदन्ने नातिरोहति एतावा नस्य महिमा तो जायां च पुरुढः पादोश विश्वा भूतानि त्रिपादशामृतम् दिवि त्रिपादुर्धवुधैर्पुरुढ पादोशहा भवत्पुनः ततो विश्वं यक्रामशाशाने शने अभि तस्माद्विराजायद्विराजो अधिपुरुढः स जातो अत्यारिश्च निर्पद्यां भूमि दिश स्रोतात् यत्पुरुषेण विधा देवा यज्ञमतं मत वसन्तो अस्यासीदानं ग्रीष्म इद्म शरद्दविः तं यज्ञं वरीषि प्रोक्षं पुरोढं जातमग्नतः तेन देवा अजन्तसाध्यारूढायश्च ये तस्माद्यज्ञ सर्वहूत सम्भ्रोतं प्रणधाजम् पशूनुताश्च क्लेवायव्यान् नारण्यां ग्राम्याश्च ये तस्माद्यज्ञ सर्वहूत रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्यजु तस्माद्जायत तस्मादश्वाजायन्त एकेचो अभयादतः गावो अजज्ञिरे तस्मात् तस्माज्जाता अजावयाः यत्पुरोढं यदधो कथिदा व्याकल्पयन् मुखं किमाशको भावुकावुरुपादा उच्यते ब्राह्मणो अश मुखमासि भावुरा अजन्या कृतः ऊरु तदाशयद्वैषा पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जाचक्षो सूर्यो अजायत मुखादिन्द्राश्चाग्निश्च प्राणाद्वायुराजायत नाभ्यासिदन्तरिक्षं श्रेष्णो द्यौ समावर्तत पद्भ्यां भूमि दिश श्रोता तथा लोकाम् अकल्पयन् सप्तास्या आसन् परिग्रह त्रिसप्त समिध कृताः देवायज्ञनं तन्माना अबद्धं पुरोढं पशुं यज्ञेन यज्ञमागजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सचन्त यत्र पूर्वे साध्या सन्ति देवाः। अतो देवा अमन्त्रणो यतो विष्णो ऋचक्रमे पृथिव्या सप्तधामाभिः
ओम अतो देवा अमंतनो यतो विष्णु ऋचक्रमे पृथिव्या सप्तदामाभिः अयन्ते अस्वर्यत सोमा वरिभिस्रुतः जुषानिन्द्र हरिभिर्न आगयाहं रुदंसुदम् ओम अस्य वामस्य पलितस्य होत तस्य भ्राता मध्यमो अस्तिष्णाः पृथियो भ्राता घृतप्रोष्ठस्यात्रा पश्यं विश्वतो सप्तपुत्रम् ओम स्वाधीष्टयामधीष्टया पवास्य सोमदाराय ओम इन्द्राय पातवे सुतः ओम सोमः पुनानो अर्हति सहस्राधारो अत्यभि वायोरिन्द्रासनिष्कृतम् प्रणायिन्दो महेतना ऊर्मिन् बिभ्रदर्शति अभिदेवायाक्षते ओम हिन्वन्ति सूरमुस्रय सारो जामहस्पतिम् महामिन्दुमयीवाः ओम पावमानं परं ब्रह्म ये पनन्ति मनीषिणः सप्त जन्म भवेदि प्रोधनाढ्यो वेदपारगः दशो तनामृचाञ्चैव पावमानि शतानि शत एतं जुमं जपेत् मन्त्रं घोरं मृत्युभयं हरेत् आनो भद्राकृता वयं तो विश्वत दग्धासु अपरीतासु उद्भिदाः देवानो यत सद्मिद्रुते असन्न प्रायुरक्षितारो दिवे दिवे हंससु जिदर्वसु दोता वेदि शरति तिर्धुनो नसत नृसध्वा नसध्रुत सद्भ्यो मसद्या गोजारुतजा अद्रिजारुतम् श्री गुरुभ्यो नमः ओम हिरण्यवर्णामरिणीं सुवर्णादसहस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनापगामिनीं यस्यां हिरण्यमिन्द्रयं गामश्वं पुरोढानहं अश्वपूनां रतमध्यामसिना प्रबोधिनीं श्रियो देवीमुपभये श्रीमा देवी ज्योष्णां कांसो स्थितां हिरण्यप्राकारां मार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिवोपवये श्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियो लोके देवजूढामुदारां तां पद्मिनीमीं शरणमहं प्रपादे अलक्ष्मीर्मे न च तां तारोणोमि आदित्यवन्ने तपसो दिदातो वनस्पतिस्तव रुक्षो त्वबिल्वः तस्य फलानि तपसा नोदन्तु मायान्त भायाश्च भाया लक्ष्मीः उपैतु मां देवसक कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टे किं कीर्तिं वृद्धिं ददातु मे शुक्लिपासां मनां ज्येष्ठां लक्ष्मीर्नाशयानिम् अभूतिं रसमद्धिं च सर्वाणि घ्रमे ग्रहात् गन्धद्वारां दरां दुष्टां नित्यपुष्टां करीचिनीम् ईश्वरीं सर्वभूतानां तामिवोपवये श्रियं मनः सका मम कोतिं वाच सत्यसी मयि पशूनारूपमन्यस्य मयि श्रीश्रयतां यशाः कर्दमेन प्रजा भूत्वा भवतं भवकर्दम श्रियो वासयामि कुले मातरं पद्ममालिनीम् आपसजन्तु शिघ्राणि चिक्रीता वसमे गृहे निचा देवी मातरं श्रियो वासयामि कुले आधां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्तां यस्कनिं यष्टिं सुवर्णाय ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनापगामिनीं यस्यां हिरण्यं प्रभूत्वं गावो दाशोष्मान्देयं पुरोढानहम् यशुचिः प्रयतो भूत्वा जूयादाजमनम् श्रियपञ्चदश सञ्च श्रीकाम सततं जपेत पद्मानने पद्मिनी पद्मकोशे पद्मपुये पद्मदलायताक्षि
విశ్వప్రియే విశ్వమనోనకూలే త్వత్పాదక మహిసన్నిధస్వ పద్మాననే పద్మవూరు పద్మాక్షీ పద్మసంభవే తన్మే భజసి పద్మాసి ఏన సౌఖ్యం లభామ్యహం అశ్వదాయీ గోదాయి ధనదాయి మహాధని ధనమే లభతా దేవీ సర్వకామాంశ దేహి మే పుత్ర పౌత్ర ధనం దానిం అస్తి స్వాదిఘవే రతం ప్రజానా భవశీ మాత ఆయుష్మంత కరోతు మే ధనమగ్ని ధన వాయు ధన సూర్యో ధన వసు ధనమింద్రో బృహస్పతి వరుణం ధనమస్విన వైనాతేనం సోమం పిబ సోమం పిబతు రుద్ర సోమం ధనస్ సోమినో మహ్యం దాతు సోమినః న క్రోధో న చ మాసవ్యం న లోభో నాశుభామతి భవంతి కృత పుణ్యానా భక్తానా శ్రీ సూక్తం జపేత్ సరసి జలయే సరోజ హస్తే ధవరత్నాం శుభకందమాద్య శోభే భగవతి వరివల్లభే మనోజ్ఞే త్రిభువన కరి ప్రసీత మహ్యం విష్ణుపత్ని క్షమా దేవీ మాధవీ మాధవ ప్రియం లక్ష్మీం ప్రియ సఖీం దేవీం నమామ్యచ్యుత వల్లభాం మహాలక్ష్మీ చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత ఆనందకదమక్లీతీత ఇవ ఇశ్రుద హృదయశ్రియపుత్రాం చ శ్రీదేవీర్దేవత చంద్రాభాం శ్రియమీశానా సూర్యాభాం శ్రియమీశ్వరీం చంద్రసూర్యాగ్నిశంకాశాం శ్రియం లక్ష్మీముపాస్మహే శ్రీవర్చస్వమాయుష్యమారోగ్యమావిధాక్షుభమానం మయ్యతే ధనం ధాన్యం పశుం భవ పుత్రలామం సతతం దీర్ఘమాయుః క్రమం రోగశ్చ దారిద్ర్యం తాపక్షుద్ధ ప్రముత్యః భయం శోకమనస్తాపా నశ్యంతు మమ సర్వదా. ఓం శ్రీగురుభ్యో నమః. ఓం సహస్రశేషం దేవం విశ్వాఖం విశ్వశంభువం విశ్వం నారాయణం దేవం అక్షరం పరమం పదం యో వేదాదౌ సురప్రోక్తో వేదాంతే చ ప్రతిష్ఠితః తస్య ప్రకృతిలీనస్వ యః పరస్వ మహేశ్వరః విశ్వతః పరమా నిత్యం విశ్వం నారాయణం హరిం విశ్వమేవేదం పురుష తద్విశ్వముపజీవతి పతిం విశ్వస్యాత్మే స్వరగుం శాశ్వతగుం శివమచ్యుతం నారాయణం మహాజ్ఞేయం విశ్వాత్మానం పరాయణం నారాయణ పరో జ్యోతిరాత్మా నారాయణ పరః నారాయణం పరం బ్రహ్మ తత్వం నారాయణ పరః నారాయణ పరో ధ్యాతా ధ్యానం నారాయణ పరః జ్ఞానం నారాయణ పరః యచ్చ కించిత్ సజత్ సర్వం దృశ్యతే శూయతే పివ తంతర్భయశ్చ గుం తత్ సర్వం వ్యాప్య నారాయణ స్థితః అనంతమవ్యయం కవిగుం సముద్రేంతం విశ్వశంభువం పద్మకోశం గమాక్యాశం ధ్యర్దయే చాప్యధోముఖం అధో నిశ్యావిషశాంతే నాభారముపరితిష్ఠతి జ్వాలమాలాకులం భాతి విశ్వస్యాయతనం హత సంతతశిలాభం లంభత్యాకోశసన్నిభం తస్యాంతే కవిగుం సువిరగుం తస్యాం ప్రతిష్ఠితః తస్య మధ్యే మహానగ్నిర్మ విశ్వాస్యాయతనం హత సోఘ్నాహారమజర కవి ఓం శిలారుక్షాదేవామదస్యాయి నారాయణ పరః తస్యాంతే త్వం దేవానామగ్నిభిషజా సచిభిః
तस्य मध्ये वह्निशिक अनियो द्वायवस्थितः निदतो यदमद्यस्य दिद्युल्लेखे वभास्वर निवारसूकवत्तनिपीताभा स्वनूपम ॐ तस्य शिकायां मध्ये अनयो द्वायवस्थितः स ब्रह्म स शिव स हरि सेन्द्र सोऽक्षर परमास्वरात ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तर्भैश्च जुङ्घुवागां विष्णुमायुः ॐ त्वं च दाप आपो ज्योतिरसमृतं ब्रह्म भूर्भुवस्वरोम् ॐ त्वं ब्रह्म त्वं विष्णु त्वं रुद्रस्त्वमिन्द्रस्त्वमग्नि त्वं वायु त्वं विष्णु त्वं ब्रह्म प्रजापतिः त्वं च दाप आपो ज्योतिरसमृतं ब्रह्म भूर्भुवस्वरोम् योपां पुष्पं वेद पुष्पमां प्रजावान् पशुमान् भवति चन्द्रमा अपां पुष्पम् पुष्पमान् प्रजामान् पशुमान् भवति ययं वेद योपा अपां पुष्पं वेद आयतन्मान् भवति अग्निर्वा अपामायतन् आयतन्मान् भवति यो अग्निरायतं वेद आयतन्मान् भवति आपो वै अग्निरायतनम् आयतन्मान् भवति ययं वेद योपा अपुष्पं वेद आयतन्मान् भवति वायुर्वा अपामायतनम् आयतन्मान् भवति ययं वेद योपामां पुष्पं वायुतं वेद यो अग्निरायतं वेद आयतन्मान् भवति ययं वेद आयतन्मान् भवति योपामायतनं वेद आयतन्मान् भवति आपो वै मुष्यपदायतनम् आयतन्मान् भवति यो मुष्यपदायतनं वेद आयतन्मान् भवति आपो वैरायतनं वेद आयतन्मान् भवति यो वरायतनं वेद आयतन्मान् भवति चन्द्रमसामायतनम् आयतन्मान् भवति यश्चन्द्रमसायतनं वेद आयतन्मान् भवति आपो वै चन्द्रमसायतनम् आयतन्मान् भवति ययं वेद योपामायतनं वेद आयतन्मान् भवति यश्चन्द्रमसायतनं वेद नक्षत्राणि मा अपामायतनम् आयतन्मान् भवति यो नक्षत्राणामायतनं वेद आयतन्मान् भवति यश्च नक्षत्राणामपामायतनम् आयतन्मान् भवति ययं वेद योपामायतनं वेद आयतन्मान् भवति पर्जन्यो अपामायतनम् आयतन्मान् भवति यः पर्जन्यस्यायतनं वेद आयतन्मान् भवति ॐ आपो वै पर्जन्यस्यायतनम् आयतन्मान् भवति ययं वेद योपामायतनं वेद आयतन्मान् भवति यः संवत्सरायतनं वेद आयतन्मान् भवति यः संवत्सरायतनम् आयतन्मान् भवति आपो वै संवत्सरायतनम् आयतन्मान् भवति ययं वेद योऽप्सुना वयं प्रतिष्ठितां वेद प्रत्ये प्रतिष्ठति ॐ राजादिराजाय प्रसंयसाहिने नमो वयं वै श्रवणाय कुर्मै समे कामान् कामां कामहं कामेश्वर वै श्रवण ददातु कुबेराय वै श्रवणाय महाराजाय नमः जातवेदशेषु नमाम सोमामराति यतो निदहाति वेदः स नः प्रधदति दुर्गानि विश्वा नावेव चिन्नो दुरितात्यग्निः तामग्निवर्णा तपसा जनन्ति वै लोचने कर्म बले दुरुष्टां दुर्गां देवी शरणं हं प्रपद्ये सा सुतलसुतसे नमः अग्ने त्वं पावयानव्यो स्वस्तान् दुर्गानि दुर्गानि विश्वा ऊढप्रत्वी बहुलान उर्वी भवातोकायतनया यशयोः विश्वानि नोः दुर्गः जातवेदः चिन्वन्दना वा दुरितातिपर्ढे
అగ్నే అత్రివన్నమ సాగృణానో మాకం భోజ వితాతనూనా అమ్మ విశ్వానినో దుర్గ జాతవేదాసింద్వంతనావాదురితాతి పరిఠే అగ్నే అత్రివన్నమ సాగృణానో అస్మాకం భోజ వితాతనూనా అమ్మ కృతనాజితమగ్నిగం సగవేమ సదస్యాత సన భవసి దుర్గాని విశ్వా సాక్షాద్ నద్య దేవ దురితాతిగ్ని గౌరీర్మే మాయా సలిలాని తక్షతే గబదీదాసి దుష్పదే అష్టాపదే భవౌ వశీ సహస్రాక్షరా పరమేయో అమన్ కాత్యాయనాయ విద్మహే కన్యాకుమారి ధీమహి తన్నో దుర్గే ప్రచోదయాత్ కాండాత్ కాండా పరోహంతే పరుఢ పరుఢ స్పరే ఏవానో దూర్వే ప్రతరణో సహస్రేణ శతేన చ యా సతేన శతవో మృద్మానాముగ్ధాంబజే సచిభి ఓం అశ్వక్రాంతే రతక్రాంతే విష్ణుక్రాంతే వసుందర శిరసా ధారయిష్యామి తక్షణా పరమాపదే ఓం స్వస్తి సామ్రాజ్యం భోజం స్వరాజ్యం వైరాజ్యం స్వామహారాజమాధిపత్యమేం సమంత్రపర్యా ఈశా సారభౌమ సారవాయి శాంతాదాత్ పరాధాత్ పృథివ్యై సముద్రపర్యంతా ఆయాకరాళితి తదపేఠ శ్లోకో భిగీత మృత పర్వేష్టారో మృతస్యావసం గృహే ఆవీషు దక్షకాంపై విశ్వేదే వాసభాసదైతి సంషతనముభయం సమాకృతమస్తుభ్యం దత్తాన్ వరుణస్య మన్యో భ్యందదా నారద ఏషో శత్రవ పరాజితాసో అపనిలయంతాం స్వస్తి మంత్రార్థా సత్యా సంతు చతుర్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు రాజా ధార్మికో భవతు సర్వే జనా సుఖినో భవంతు విశ్వాత్మక శ్రీ భవాని శంకరాయ నమః వేదోక్త మంత్ర పుష్పాంజలిం సమర్పయామి ఓం.